அனைவருக்கும் எஸ்பி ஸ்லோகாஸின் இனிய வணக்கம். தேவி நாராயணீயம் 17வது தசகத்திலிருந்து 20வது தசகம் வரை உள்ள ஸ்லோகங்களை மட்டும் இந்த பதிவில் நாம் பார்க்கலாம். ஸ்ரீ குருப்யோ நமஹ. 17வது தசகம் சுதர்சன கோசல பிராப்திஹி. யுதாஜிதம் சத்ருஜிதம் ச ஹத்வா ரணாங்கனஸ்தானுதிபிः பிரசன்னாம் சுபாஹுமுக்யானனுகிருஹ்ய பக்தான் சர்வேஷு பஷ்யத்சு திரோததாத. पृष्टो नृपान् प्राह सुदर्शनस्तान् दृष्टा भवद्भिः खलु सर्वशक्तां या निर्गुणा योगिभिरप्यदृश्या दृश्या च भक्तैः सगुणा विनीतैः। या राजसीदं सृजतीव शक्तिः या सात्विकी पालयतीव विश्वं या तामसी संहरतीव सर्वं सद्वस्तु सैवान्यदशत्समस्तं। भक्तार्तिहन्त्री करुणामयी सा भक्तद्रुहां भीतिकरी प्रकामं वसन् भरद्वाजतपोवनान्ते चिराय मात्रा सहतां भजेऽहम्। तामेव भक्त्या भजतेह भुक्तिमुक्तिप्रदामस्तु शुभं सदा वः। श्रुत्वेदमानं रमुकास्तदेति सम्मन्त्र्य भूपाश्च ततो निवृत्ताः। सुदर्शनो मातृवधूसमेतः सुबाहुमापृच्छ्य रथाधिरूढः पुरीमयोध्यां प्रविशन् पुरेव सीतापतिस्तोषयति स्म सर्वान्। लीलावतीं प्राप्य विमातरं च नत्वा विषण्णां हतपुत्रतातां सदुक्तिभिः कर्मगतिः प्रबोध्य ससान्त्वयामास महिषि भक्तः। जनेषु पश्यत्सु सुदर्शनोऽत्र त्वां पूजयित्वा गुरुणाभिषिक्तः राज्ये त्वदीयं गृहमाशु कृत्वा पूजाविधानादि च संवृदत्त। तस्मिन् नृपे त्वत्सदनानि कृत्वा जनाः प्रतिग्राममपूजयंस्त्वां काश्यां सुबाहुश्च तथा करोते सर्वत्र पेतुः करुणाकटाक्षाः। न कर्मणा न प्रजया धनेन न योगसाङ्ख्यादिविचिन्तया च न च व्रतेनापि सुखानुभूतिः भक्त्यैव मर्त्यः सुखमेति मातः। नाहं सुबाहुश्च सुदर्शनश्च न मे भरद्वाजमुनिशरण्यः गुरुः सुहृद्बन्धुरपि त्वमेव மகேஸ்வரி துவாம் சததம் நமாமி. 18வது தசகம் ராமகதா. सूर्यान्वये दाशरथी रमेशः रामाभिधो भूद्भरतोऽथ जातः ज्येष्ठानुवर्ती खलु लक्ष्मणश्च शत्रुघ्ननामापि जगद्विधात्री। विमातृवाक्योजितराज्यभोगो रामः स सीतः सह लक्ष्मणश्च चरञ्जटावल्कलवानरण्ये गोदावरीतीरमवापदेवी। तं वञ्चयन् रावण एत्यमायी जहार सीतां पतिरूपधारी। रामस्य पत्नी विरहातुरस्य श्रुत्वा विलापं वनमप्यरोधीत्। श्रीनारदोऽभ्येत्य जगादरामं किं रोदिषि प्राकृतमर्त्यतुल्यः त्वं रावणं हन्तुमिहावतीर्णः हरिः कथं विस्मरसीदमार्य। कृते युगे वेदवतीति कन्यां हरिं श्रुतिज्ञा पतिमाप्तुमैच्छत् सा पुष्करद्वीपगता तदर्थं एकाकिनी तीव्रतपश्चकार। श्रुता तया भूतशरीरि वाक्ते हरिपतिर्भाविनि जन्मनि स्यात्। निशम्य तदृष्टमनास्तथैव कृत्वा तपस्तत्र निनाय कालम्। तां रावणः कामशराधितः संश्चकर्ष सा च स्तवनेन देवीं प्रसाद्य गोपारुणलोचनाभ्यां निरीक्ष्य तं निश्चलमाततान। शशापतं च त्वमरे मदर्थे स बान्धवो राक्षसनङ्क्ष्यसीति। स्वं कौनपस्पृष्टमशुद्धदेहं योगेन सद्यो विजहौ सती सा। जाता पुनः सा मिथिलेशकन्या काले हरिं त्वां पतिमापदैवात्। सहन्यतां सत्वरमाशरेन्द्रः तन्नाशकालस्तु समागतश्च। तदर्थमाराधय लोकनाथां नवाहयज्ञेन कृतोपवासः। प्रसाद्यतामेव सुरानराश्च कामान् लभन्ते शुभमेव ते स्यात्। इत्यूचिवांसं मुनिमेव राम आचार्यमाकल्प्य स लक्ष्मणस्त्वां सम्पूज्य सुस्मेरमुखीं व्रतान्ते सिंहाधिरूढां च पुरो ददर्श। भक्त्या नतं तं धृतमात्तराम हरिस्त्वमंशेन मदाज्ञयैव। जातो नरत्वेन दशास्य हत्यै ददामि तच्छक्तिमहं तवेह। श्रुत्वा तवोक्तिं स हनूमदाद्यैः साकं कपीन्द्रैः कृतसेतुबन्धः। लङ्कां प्रविष्टो हतरावणाद्यः पुरीमयोध्यामगमत्स सीतः। हा देवि भक्तिर्न हि मे गुरुश्च न चैव वस्तुग्रहणे पटुत्वं। सत्सङ्गतिश्चापि न ते पतन्तु कृपाकटाक्षा मयि ते नमोऽस्तु। 19வது दशकं भूम्याः दुःखम्। पुराधरा दुर्जनभारधीनां समं सुरभ्या विबुधैश्च देवीं विधिं समेत्य स्वदशामुवाच स चानय क्षीरपयोनिधिं तान्। स्तुतो हरिपद्मभवेन सर्वं ज्ञात्वा किलान् साञ्जलिबन्धमाह। ब्रह्मन् सुरानैव वयं स्वतन्त्रा दैवं बलीयः किमहं करोमि। दैवेन नीतः खलु मत्स्य कूर्म कोलादिजन्मान्यवशोऽहमाप्तः। नृसिंहभावादधिभीकरत्वं हयाननत्वात् परिहास्यतां च। जातः पुनर्दाशरथिश्च दुःखात् दुःखं गतोऽहं विपिनान्तचारी। राज्यं च नष्टं दयिता हृता मे पिता मृतोहा प्लवगा सहायाः। कृत्वा रणं भीममरिं निहत्य पत्नीं च राज्यं च पुनर्गृहीत्वा। दुष्टापवेदेन पतिव्रतां तां विहाय हा दुर्यशशाभिषिक्तः। यदि स्वतन्त्रोऽस्मि ममैव मार्तिः न स्याद्वयं कर्मकलापबद्धाः। सदाभिमायावशकास्ततोऽत्र मायाधिनाथां शरणं व्रजामः। इतीरितैर्भक्तिविनम्रशीर्षैः निमीलिताक्षैर्विबुधैः स्मृता त्वं। प्रभादशन्त्येव जपासुमाङ्गी तमोनिहन्त्री च पुरस्थितात्। जाने दशां वो वसुदेवपुत्रः भूत्वा हरिर्दुष्टजनान्निहन्ता। तदर्थशक्तिरहमस्य दद्यां अंशेन जायेय च नन्दपुत्री। यूयं च साहाय्यममुष्य कर्तुम् अंशेन देवा दयिता समेताः। जाये त्वमुर्व्यां जगतोऽस्तु भद्रम् एवं विनिर्दिश्य तिरोदधाथ। विचित्रदुष्टासुरभावभार निपीडितं मे हृदयं महेशी। अत्रावतीर्येदमपाकुरुत्वं माता हि मे ते वरदे नमोऽस्तु। 20வது दशकं। देवकीपुत्रवधम्। अतोरुपुण्ये मथुरापुरे तु विभूषिते मौक्तिकमालिकाभिः श्रीदेवकीशौरिविवाहरङ्गे सर्वैः श्रुतं व्योमवचस्फुटार्थम्। अवेहि भो देवकनन्दनायाः सुतोष्टमक्कं सतवान्तकस्यात् श्रुत्वेति तां हन्तुमसिं दधानः कंसो निरुद्धो वसुदेवमुख्यैः। अताह शौरिशृणु कंसपुत्रान् ददामि ते स्याशपथं करोमि। एतद्वचो मे व्यभिचर्यते चेन् मत्पूर्वजाता नरके पतन्तु। श्रद्धाय शौरेर्वचनं प्रशान्तः तां देवकीं भोजपतिर्मुमोच। सर्वे च तुष्टा यदवो नगर्यां तौ दम्पती चोषतुरातमोदम्। काले सती पुत्रमसूत तातः कंसाय निःशङ्कमदात्सुतं स्वं। हन्तानमेयं शिशुरित्युदीर्य तं प्रत्यदात् भोजपतिश्च तस्मै। अताशु भूभारविनाशनाख्य त्वन्नाटकप्रेक्षणकौतुकेन श्रीनारदः सर्वविधेद्य कंसम् अदृश्यहासं सकलं जगाद। त्वं भूपदैत्यः खलु कालनेमिः जगत्प्रसिद्धो हरिणा हतश्च। ततोऽत्र जातोऽसि सुराहरिश्च त्वां हन्तुमिच्छन्त्यधुनापि शत्रुम्। देवास्तदर्थं नररूपिणोऽत्र व्रजे च जाता वसुदेवमुख्याः। नन्दादयश्च त्रिदशायिमेन विस्रम्भनीया न च बान्धवास्ते। त्वं व्योमवाणीं स्मर देवकस्य पुत्र्या सुतेष्वष्टमतां गतः सन्। स त्वां निहन्ता हरिरेव शत्रुः अल्पोऽपि नोपेक्ष्य इतीर्यते हि। सर्वात्मजानां नृपमेलने स्याः सर्वेष्टमास्युः प्रथमे च सर्वे। मायाविनं विद्धि हरिं सदेति गते मुनौ क्रोधमियाय कंसः। स देवकी सूनुमरं जगान कारागृहे तां पतिमप्यबध्नात्। तयो सुतान् षट् खलु जातमात्रान् हत्वा कृतं स्वं हितमेव मेने। कायेन वाचा मनसेन्द्रियैर्वा मा जातु पापं करवाणि देवी। ममास्तु सत्कर्मरतिः प्रियस्ते भवानि भक्तं कुरु मां नमस्ते. 17, 18, 19, 20 ஆகிய தசகங்களின் ஸ்லோகங்கள் நிறைவடைந்தன. இது போன்ற ஆன்மீக பதிவுகளுக்கு மறக்காமல் நம்ம சேனலை சப்ஸ்கிரைப் பண்ணிக்கோங்க. நல்லதே நடக்கட்டும், நன்மையே பிறக்கட்டும். நன்றி, வணக்கம்.